श्री गणेशाय नमः। अथ श्री गणपत्याथर्वशीर्षम्। ॐ भद्रं कर्णेभिः शृणुयाम देवाः, भद्रं पश्येमाक्षभिर्यजत्राः, स्थिरैरङ्गैस्तुष्ट्वा गुंसहस्तनुभिः व्यसेम देवहितं जदायुः। ॐ स्वस्ति न इन्द्रो वृद्धश्रवाः, स्वस्ति नः पूषा विश्ववेदाः, स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः, स्वस्ति नो बृहस्पतिर्दधातु। नमस्ते गणपतये, त्वमेव प्रत्यक्षं तत्त्वमसि, त्वमेव केवलं कर्तासि, त्वमेव केवलं धर्तासि, त्वमेव केवलं हर्तासि, त्वमेव सर्वं खलविदं ब्रह्मासि, त्वं साक्षादात्मासि नित्यं, ऋतं वच्मि सत्यं वच्मि, अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचा नवशिष्यम् अवपश्चात्तात अवपुरस्तात अवचोत्तरातात अवदक्षिणतात अवचोर्धातात अवधरातात। शर्वतो मां पाहि पायिषमन्तात्। त्वं वाङ्मयस्त्वं चिन्मयः, त्वम् आनन्दमयस्त्वं ब्रह्ममयः, त्वं सच्चिदानन्दाद्वितीयोऽसि, त्वं प्रत्यक्षं ब्रह्मासि, त्वं ज्ञानमयो विज्ञानमयोऽसि। सर्वं जगदिदं त्वत्तो जायते, सर्वं जगदिदं त्वत्तिष्ठति, सर्वं जगदिदं त्वयि लयमेष्यति, सर्वं जगदिदं त्वयि प्रत्येति। त्वं भूमिरापो नलो नीलो नभः, त्वं चत्वारि वाक्पदानि, त्वं गुणत्रयातीतः, त्वं कालत्रयातीतः, त्वं देहत्रयातीतः, त्वं मूलाधारस्थितोऽसि नित्यं, त्वं शक्तित्रयात्मकः, त्वं योगिनो ध्यायन्ति नित्यं। त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वं इन्द्रस्त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवः स्वरों। गणादिं पूर्वमुच्चार्यं वर्णादिं तदनन्तरम्। अनुस्वरः परतरः अर्धलेन्दुलसितम्, कारेण रुद्धम् एतत्तव मनुष्यरूपं। जकारः पूर्वरूपम्, अकारो मध्यमरूपम्, अनुस्वारस्यान्त्यरूपम्, बिन्दुत्तररूपम्, नादः सन्धानम्, संहिता सन्धि, शेषा गणेश विद्या, गणकीर्षिरी, निचित् गायत्री छन्दः। श्री महागणपतिर्देवता। ॐ गं गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि, तन्नो दन्ती प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणीम्, अभयं वरदं हस्तैर्बिभ्राणं मूषकध्वजं, रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं, रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं, भक्तानुकम्पिनं देवं जगत्कारणमुच्यतम्। आविर्भूतं च सृष्टियादौ प्रकृते पुरुषात् परम्, एवं ध्यायति यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते स्थूलम्बोदराय एकदन्ताय विघ्नविनाशिने
शिवसुताय श्रीवरदमूर्तये नमः। एतदथर्वशीर्षो योधीति स ब्रह्मभूयाय कल्पते स सर्वविघ्नैर्न बाध्यते स सर्वतः सुखमेधते स पञ्चमहापापात् प्रमुञ्चते सायमधियानो दिवसकृतं पापं नाशयति प्रातरधियानो रात्रिकृतं पापं नाशयति सायं प्रातः प्रयुञ्जानो अपापो भवति। धर्मार्थ काम मोक्षं च विन्दति इदमथर्वशिष्यं शिष्याय न देयम् यो यदि मोहात् त्यासति स पापीयान् भवति शस्त्रावर्तनात् यं यं कामं धीते तं तं तेन साधयेत अनेन गणपतिमविखिञ्चति स वाग्वी भवति। चतुर्थ्यमं संजपति श विद्यावान् भवति इत्यावर्णवाक्यं ब्रह्माद्यावरणं विद्यात् न बिभेति कदाचनेति यो दूर्वाङ्कुरैर्यजति स वै श्रवणो मपो भवति यो लाजैर्यजति सैषोवान् भवति समेधावान् भवति यो मोदकशस्त्रेण यजति स वाञ्छितफलमवाप्नोति स सर्वं लभते स सर्वं लभते। अष्टो ब्राह्मणानां सम्यग्राहित्वा सूर्यवर्चस्वी भवति सूर्यग्रहे महानाद्यं प्रतिभा सन्निधो वा जप्त्वा सिद्धमन्त्रो भवति महाविघ्नात् प्रमुञ्चते महादोषात् प्रमुञ्चते महापापात् प्रमुञ्चते स सर्वविद्भवति स सर्वविद्भवति य एवं वेदा इत्योपनिषत्। ॐ सहनाववतु सहनो भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषामहे। ॐ शान्तिः शान्तिः शान्तिः।